आयुरारोग्य ऐश्वर्यानन्दकाम्य मोक्ष चतुर्विध-बलपुरुषार्थसिद्ध्यर्थस्य मम उद्योग व्यापार अभिवृद्धि मूलेनि कोटि कोटि तल्ला लक्ष्मी गणाक्षर अभिवृद्धि सिद्ध्यर्थस्य धर्मपत्नी आकृति दीर्घ सुमंगल्य सिद्ध्यर्थस्य मम कुटुम्ब मानव मानवी ज्ञान सरस्वती दक्षिणामूर्ति गिरिवंशाधीन विकल पठन मनन लोकन पूर्ण अभियास सिद्ध्यर्थं रक्षाय प्रथम संज्ञाय सिद्ध्यर्थं संगीत भरतनाट्य सकल शास्त्रकला सुन्नन्तर अभिवृद्धि सिद्ध्यर्थमस्मिन् मम गृहे आदि लक्ष्मी धान्य लक्ष्मी दैत्य लक्ष्मी गज लक्ष्मी संतान लक्ष्मी विजय लक्ष्मी विद्या लक्ष्मी ऐश्वर्य लक्ष्मी इत्यादि अष्टलक्ष्मी निरंतर निवासन सिद्धित कल्पक विनायक महागणपति प्रसादेन सकलविध शंकट दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य वल्ली देवसेना समेत सुब्रह्मण्य स्वामी अनुबोधि उपति प्रसादेन कुटुंब शुभमंगल वैभव सिद्ध्यर्थ मरीर पत्र धर्म शास्त्र प्रसादेन कुटुंब क्षेम लाभ पुत्र लाभ सिद्ध्यर्थं पृथिवी चित्र अलंकृत कामाक्षिक परस्वर चित्र अलंकृत किलांडेश्वर समेत चुंबकेश्वर स्वावायु चित्र अलंकृत नृणाम्बिका समेत कलहस्तीश्वर स्वाग्नि चित्र अलंकृत पितृसाम्बा समेत अरुणाचलेश्वर स्वागाय चित्र अलंकृत शिवकाम सुंदरी समेत चिदंबरराजेश्वर स्वाक्यादि पंचभूत चित्र अलंकृत पार्वती परमेश्वरन गृहे पाद सिद्ध्यर्थ शिखजन्म पूर्व जन्म जन्म जन्मान्तरेषु बाले वैशुकुमारी पुनर्तेषु व्यापारशम्भागिन सकल विध पापदोष निवारण अभिवृद्धि सिद्ध्यर्थस्य अलमेल मंगहा समेत मत्स्यावतार कुर्मावतार वामनावतार सिंहावतार कल्कि अवतार श्रीराम अवतार श्रीकृष्ण अवतार परशुराम अवतार दशविध अवतार स्वरूप श्री वेंकटाचलपति रंगनाथेश्वर स्वामी कृपाकटाक्षर आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य अनिमा सिद्धि लघिमा सिद्धि प्राप्ति सिद्धि प्रगाम्य सिद्धि इष्ट सिद्धि प्रसिद्ध सिद्धि अष्ट सिद्धि देवदान अष्टविध ऐश्वर्य अभिवृद्धि सिद्ध्यर्थ सरस्वती ब्रह्मा प्रसादेन षद्बुद्धि षट्मंगल सिद्ध्या अनुग्रहेण आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य वास्तु ब्रह्म वास्तु पुरुष प्रसादेन लोके नगर आलय आश्रम सकल वास्तु दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य आदित्यादि नवग्रहे सकल नवग्रह दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य सर्पदोष निवारण सिद्ध्यर्थ कालदोष निवारण सिद्ध्यर्थस्य भूमि दोष भूमि लाभ कृपाकटाक्षर सिद्ध्यर्थस्य दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य महाश्री कल्पकवल्ली देवी कृपाकटाक्षर सिद्ध्यर्थस्य ओम देव्यै नमः सुंदरिण्यै नमः गुणेश्वर्यै नमः महामन्त्राय नमः एकांधराय नमः एकनायिन्यै नमः एकरूपिण्यै नमः शूलसुष्मरूपिण्यै नमः मनोन्मन्यै नमः शङ्करामजनभक्तिन्यै नमः दयारूपिण्यै नमः भक्तिप्रियाय नमः भद्रकाल्यै नमः भक्तिप्रियाय नमः विष्णुरूपिण्यै नमः सुष्मरूपिण्यै नमः पुरण्याय नमः पुरणाय नमः पवित्राय नमः पद्मधारिण्यै नमः इन्द्राण्यै नमः ईशान्यै नमः पार्वतीन्यै नमः नारायण्यै नमः महालक्ष्मीन्यै नमः महादेवीन्यै नमः नार्यै नमः वायुवेगिन्यै नमः अदाय नमः सत्योज्ज्वलवासिन्यै नमः षोडशकालरूपिण्यै नमः आकाशरूपिण्यै नमः डमर्गधारिण्यै नमः खड्गाङ्गधारिण्यै नमः कमलधारिण्यै नमः अनुधारिण्यै नमः मुक्तिप्रदिन्यै नमः चक्रधारिण्यै नमः गदाधारिण्यै नमः अनेकमूर्तप्रदिन्यै नमः वरप्रदिन्यै नमः शिवप्रियप्रदिन्यै नमः भक्तवत्सलप्रदिन्यै नमः काम्ये नमः भुवनेश्वर्यै नमः दिव्ये नमः महारुद्रिण्यै नमः पशुप्रियन्यै नमः आदिलक्ष्मीन्यै नमः धान्यलक्ष्मीन्यै नमः दैव्यलक्ष्मीन्यै नमः गजलक्ष्मीन्यै नमः सन्तानलक्ष्मीन्यै नमः विजयलक्ष्मीन्यै नमः विद्यालक्ष्मीन्यै नमः ऐश्वर्यलक्ष्मीन्यै नमः मुक्तिप्रदिन्यै नमः सर्वरक्षप्रदिन्यै नमः प्रजापतिप्रदिन्यै नमः खड्गङ्गरप्रदिन्यै नमः कैलासमूर्तप्रदिन्यै नमः श्रीमन्महाश्री कल्पकवल्ली कृपाकटाक्षर आशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य श्री कल्पकवल्ली देवी नमो नमः। ओम नमस्तेस्तु गणपतिमेवं प्रत्यक्षं वृद्धास्मि एकदेवं मत्तास्मेवं सर्वं कल्पितं ब्रह्मासि तुं साक्षादात्मा नित्यं कृतं वस्मिं सत्यं वस्मिं नवब्रह्मारं नवभादारं अवरुषाणभिष्यानमबोध्रात्तादवजोत्तादवभात्तादे सर्वरूमां पाहि पाहि समन्तात् ब्रह्ममयस्तं चिन्ममयात् आनन्दमयस्तं ब्रह्ममयः सच्चिदानन्दादियोऽसि ज्ञानमयो विज्ञानमयो श्रीतुं सर्वं दिष्टिदितं। तुम सर्वं सिद्ध्यैः तुम भूमिराभो निलो निलो रवः तुम तत्पाधारी तुम भागपतेने तुम गुणत्रियादि जगत तुम देगत्रियादि जगत तुम मूलाधारी सिद्धियो सिद्ध्यं तुम ब्रह्मस्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुवस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्सुः सर्वमङ्गलमङ्गल्ये शिवे ते सर्वाश्रये शरण्ये त्र्यम्बिके देवी गौरी नारायणी नमोऽस्तु महादेवी चवद्महे शिवपत्न्ये श्रीमन्नो अवन्ति प्रचोदयात् महादेवे चवद्महे कन्याकुमार्याय श्रीमन्नो अर्पकावल्ली देवी नमो नमः। अधिदेवता प्रतिदेवता श्री श्रीमन्महाश्रीगुरुनाथेश्वर समेत श्री अर्पकावल्ली देवी नमो नमः। ॐ यो पुष्पं वेद कुसुमान् कुसुमान् प्रभापुष्पं कुसुमान् कुसुमान् भवति एवं वेद यो भायतनं वेद आयतनवान् भवति वेदोत्तरमन्त्रपुष्पकसत्रं सकलसाम सर्पाञ्जलिं दर्शयामि नानाविध वेदोत्तर परममन्त्रपुष्पं गुहार्पयामि श्रीकल्पकावल्ली देवी नमो सर्वपुष्पं दर्शयामि।